सदाशिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां श्रुति स्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं श्री गुरुभ्यो नमः। मूक पंचशति कटाक्ष शतकम् मोहांधकार निवहं विनिहन्तु मीडे मूकात्मनामपि महाकविता वदान्यान् श्रीकांचिदेश शिशिरीकृति जागरूकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममताग्रह मोक्षणानि माहेन्द्रनीलरुचि शिक्षण दक्षिणानि कामाक्षि कल्पित जगत् त्रय रक्षणानि त्वद्वीक्षणानि वरदान विचक्षणानि आनंग तंत्र विधि दर्शित कौशलानां आनंद मंद परिगूर्णित मंतराणां तारल्यमंब तव ताडित कर्णसीम्नां कामाक्षि केलति कटाक्ष निरीक्षणानां कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमणीयमृदुस्मितेन मामाञ्चितेन तव किंचन कुंचितेन कामाक्षितेन शिशिरी कुरु वीक्षितेन साहायकं गतवती मुहुरुर्जुनस्य मंदस्मितस्य परितोषित भीमचेताः कामाक्षि पांडव चमूरिव तावकीना कर्णांतिकं चलति हंत कटाक्ष लक्ष्मीः तं क्षणान्नयतु मे परिताप सूर्यं आनंद चंद्रमसं आनयतां प्रकाशं कालांधकार सुषमां कलयं दिगंते कामाक्षि कोमल कटाक्ष निशागमस्ते ताटांक मौक्तिक रुचांकुर दंतकांतिः कारुण्यहस्तिप शिखामणिनादिरूढः उन्मूलयत् अशुभ पादपम् अस्मदीयं कामाक्षि तावक कटाक्ष मतंगजेन्द्रः छायाबरेण जगतां परितापहारी ताटंकर नमणि तल्लज पल्लव श्रीः कारुण्य नाम विकिरण मकरंद जालम् कामाक्षि राजति कटाक्ष सुरद्रुमस्ते सूर्याश्रय प्रणयिनी मणिकुंडलांशु लौहित त्यकोकनद कानन माननीया यांति तव स्मरहरानन कांति सिंधुं कामाक्षि राजति कटाक्ष कलिंद कन्या प्राप्नोति यं सुकृतिनं तव पक्षपातात् कामाक्षि वीक्षण विलास कला पुरंद्री सद्यस्तमेव किल मुक्तिवदुर्वृणीते तस्मान्नितान्तमनयोः इदमैकमत्यं यान्ति सदैव मरुताम् अनुकूलभावं ब्रूवल्लिशक्ति
क्रदनुको उल्लसिता रसार्द्रा कामाक्षि कौतुक तरंगित नीलकंठा कादंबिनीव तव भाति कटाक्षमाला गंगाम्बसि स्मितमये तपनात्मजेव गंगाधरो रसी नवोत्पलमालिकेव वक्त्र प्रभा सरसी शैवलमण्डलीव कामाक्षि राजति कटाक्ष रुचिच्चटाते संस्कारतः किमपि कन्दलितान्दसज्ञ केदारसीम्नि सुदियाम् उपभोगयोग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूः शतिपथाक्रम जागरूकः कैवल्यमेव किमो कल्पयतेन ताणां कामाक्षि चित्रमपि ते करुणाकटाक्षः सज्जीवने जननि चूतशिली मुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भणे च ममता ग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधन्ते नीलोऽपि रागमधिकं जनयन् पुरारेहे लीलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वत्पाङ्गपातः कामद्रुहो हृदययन्त्रणजागरूका कामाक्षि चञ्चल दृगञ्चल मे कलाते आश्चर्यमम्ब भजतां जटिति स्वकीय सम्पर्क एव विदुणोति समस्तबन्धान् कुण्टीकरोतु विपदं मम कुञ्चितभ्रू चापाञ्चितश्रितविदेह भवानुरागः रक्षोपकारमणिशं जनयन् जगत्यां कामाक्षि रामयिव ते करुणाकटाक्षः श्रीकामकोटिशिव लोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातं माहात्म्यशेवदिरसौ तव दुर्विलङ्घ्य संसारविन्द्यगिरि कुण्टनकेलिचुञ्चुः धैर्याम्बुदिं पशुपतेः चुलकीकरोति कामाक्षि वीक्षण विजृम्भणकुम्भजन्मा पीयूषवर्षशिशिरा स्फुटदुत्पलश्री मैत्री निसर्गमधुरा कृततारकाप्तिः कामाक्षि संसृतवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वदपाङ्गमाला अम्बस्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्बोजकाननमिव अञ्चितकण्टकाभं भृङ्गेव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिः त्वदपाङ्गमाला केश
प्रभा पटल नील वितान जाले कामाक्षी कुंडल मणि छवि दीप शोभे शंके कटाक्ष रुचिहि अंगतले कृपाक्या शैलूषिका नटति शंकर वल्लभेते अत्यंत शीतलम् अतन्द्रयतु क्षणार्धम् अस्तोक विभ्रमम् अनंग विलासकंदम् अल्पस्मिताद्रुतम् अपार कृपा प्रवाहम् अक्षिप प्ररोहमचिरान् मयि कामकोटि मन्दाक्षरागतरलीकृति पारतन्त्र्यात् कामाक्षि मन्तरतराम् त्वदपाङ्गडोलाम् आरुह्य मन्दमति कौतुकशाली चक्षुः आनन्दमेति मुहुः अर्धशशाङ्कमौलेः त्रयम्बकम् त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गविहारसरसि करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयम् कामाक्षि विश्वमपि वीक्षण भूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः ब्रूवल्लरी वशकरी भुवनानि गेहम् रूपं त्रिलोकनयनामृतम् अम्बतेषां कामाक्षियेषु तव वीक्षण पारतन्त्री माहेश्वरं जटिति मानसमीनमम्ब कामाक्षि धैर्यजलदौ नितरां निमग्नम् जालेन शृङ्खलयति त्वदपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मत्य बोधकमलाकरमम्बजाड्य स्तम्भे रमं मम मनो विपिने भ्रमन्तं कुण्टीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षितावककटाक्ष महाङ्कुशेन उद्वेल्लितस्तबकितैः ललितैर्विलासैः उत्ताय देवि तव गाढकटाक्षकुञ्जात् दूरं पलाययतु मोहमृगीकुलं मे कामाक्षि सत्वरम् अनुग्रहकेसरीन्द्रः स्नेहादृतां विदलितोत्पलकन्तिचोरां जेतारमेव जगदीश्वरी जेतु कामः मानोद्धतो मकरकेतुरसौ दुनीते कामाक्षितावक कटाक्षकृपाणवल्ली श्रौतीं व्रजन्नपि सदा सरणिं मुनीना कामाक्षि सन्ततमपि स्मृतिमार्गगामी कौटिल्यमम्बकतम् अस्थिरताञ्च दत्ते चौर्यञ्च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीप निवासलोलम् प्रीत्यैव पाटयति वीक्षणदेशिकेन्द्रः कामाक्षि किन्तु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुः स्तबकितस्मितपेनराशौ कामाक्षि वक्त
तत्र रुचि संचय वारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलित मेदुरतारकान्तिः ज्योत्स्नावति स्मितरुचापि कथं तनोति स्पर्धा मुहो कुवलयैश्च तथा च कोरैः कालाञ्जनञ्च तव देवी निरीक्षणञ्च कामाक्षि साम्यसरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतनपावकस्य कामाक्षि नेत्ररुचि नीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरब्बलेशसमये तव वीक्षणस्स कामाक्षि मूकमपि वीक्षणमात्रनम्रं सर्वज्ञता सकललोकसमक्षमेव कीर्तिस्वयं वरणमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्री अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसाद साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिचये न पतत्यमुन्ते कामाक्षि गाढमवलम्ब्य कटाक्षयष्टिं कामाक्षि सन्ततमसौ हरिनीलरत्न स्तम्भे कटाक्षरुचि पुञ्जमये भवत्याः बद्धोऽपि भक्तिनिगलैः मम चित्तहस्ती स्तम्भं च बद्धमपि मुञ्चति हन्त चित्रम् कामाक्षि काष्ण्यमपि सन्ततमञ्जनञ्च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यमन्वहम् अनञ्जनताञ्च भूयः स्थैर्यञ्च भक्तहृदयाय कथं ददाति मन्दस्मितस्तभकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिशिरीकृताशं कामाक्षिराजति कटाक्षरुचेः कदम्बम् उद्यानमम्बकरुणा हरिणेक्षणायाः कामाक्षि तावक कटाक्ष महेन्द्रनील सिंहासनं श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविदौ मणिकुण्डलश्रीः नीराजनोत्सव तरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सुजनैरपरोक्षितेन कामाक्षि कर्म तिमिरोत्करभास्करेण श्रेयस्करेण मधुपद्युतितस्करेण प्रेमापगापयसि मज्जनमारचय्य युक्त
तस्मितां शुक्रत भस्म विलेपनेन कामाक्षि कुंडलमणि द्युतिबिर्जटालह श्रीकंठमेव भजते तव दृष्टिपातः कैवल्यदाय करुणारसकिंकराय कामाक्षि कंदलित विभ्रमशंकराय आलोकनाय तव भक्त शिवंकराय मातर्नमोस्तु परतंत्रित शंकराय साम्राज्य मंगल विदौ मकरध्वजस्य लोलाल कालिकृत तोरण माल्य शोभे कामेश्वरी प्रचलदुत पल वैजयंती चातुर्यमेति तव चंचल दृष्टिपातः मार्गेण मञ्जुकच कांतितमोवृतेन मंदायमान गमना मदनातुरासौ कामाक्षि दृष्टिरयते तव शंकराय संकेत भूमिमचिरात् अभिसारिकेव व्रीडानुवृत्ति रमणीकृत साहचर्या शैवालितां गलरुचा शशिशेखरस्य कामाक्षि कांति सरसी त्वदपांग लक्ष्मीः मंदं समाश्रयति मज्जन केलनाय काशाय मंशुकमिव प्रकटं ददानः माणिक्य कुंडल रुचिं ममता विरोधी श्रुत्यंत सीमनिरतः सुतरां च कास्ति कामाक्षि तावक कटाक्ष यतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलद मेचकिमाततस्ते कामाक्षि शून्यम् उपमानमपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुंबति दिगंबर वक्त्रबिंबं नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्ययिति ते कतमामनन्ति शैत्येन निन्दति यतो अन्वहमिन्दुपादान् पातोरुहेण यदसौ कलहायते च वोष्टप्रभा पटलविद्रुममुद्रिते ते ब्रूवल्लिवीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि वारिबर पूरणलम्बमान कालाम्बुवाह सरणिं लभते कटाक्षः मन्दस्मितैर्दवळिता मणिकुण्डलांशु सम्पर्कलोहितरुचिः त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैः नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपा रसनिर्जराम्बः सम्पर्कपक्ष्मलरुचिः त्वदपाङ्गमाला गोभिः सदा पुररिपोः अभिलष्यमाणा दूर्वाकदम्बकविडम्बनम् आतनोति हृत्पङ्कजं मम विकास यतु प्रमुष्णन् उल्लासमुत्
పలరుచేహి తమసాం నిరోద్ధా దోషానుషంగ జడతాం జగతాం దునానః కామాక్షి వీక్షణ విలాస దినోదయస్తే చక్షుర్విమోహయతి చంద్ర విభూషణస్య కామాక్షి తావక కటాక్ష తమ ప్రరోరహ ప్రత్యంముఖం తు నయనం తిమితం మునీనాం ప్రాకాశ్యమేవ నయతీతి పరం విచిత్రం కామాక్షి వీక్షణ రుచా యుది నిర్జితం తే నీలోత్పలం నిరవశేష గతాభిమానం ఆగత్య తత్ పరిసరం శ్రవణావతం స వ్యాజేన నూనం అవయార్తనమాతనోతి ఆశ్చర్యమంబ మదానాభ్యుదయావలంబః కామాక్షి చంచల నిరీక్షణ విభ్రమస్తే ధైర్యం విదూయ తనుతే హృది రాగబంధం శంభోస్తదేవ విపరీతతయా మునీనాం జంతో సకృత్ ప్రణమతో జగదీడ్యతాంచ తేజాస్వితాంచ నిషితాంచ మతిం సభాయాం కామాక్షి మాక్షిక జరీమివ వైఖరీంచ లక్ష్మీంచ పక్ష్మలయతి క్షణవీక్షణంతే కాదంబినీ కిమయతేన జలానుషంగం బృంగావళీ కిమురరీ కురుతేన పద్మం కిం వా కళిందతనయా సహతేన భంగం కామాక్షి నిశ్చయ పదం న తవాక్షి లక్ష్మీహి కాకోల పావక త్రిణీకరణేపి దక్షః కామాక్షి బాలక సుధాకర శేఖరస్య అత్యంత శీతలతమోపి అనుపారతంతే చిత్తం విమోహయతి చిత్రమయం కటాక్షః కార్పణ్యపూర పరివర్ధితమంబమోహ కందోద్గతం భవమయం విషపాదపం మే తుంగం చినత్తో తుహినాద్రిసుతే భవత్యాః కాంచీపురేశ్వరీ కటాక్షకుటారధారా కామాక్షి ఘోరభవరోగ చికిత్సనార్థం అభ్యర్థ్య దేశిక కటాక్ష బిషక్ ప్రసాదాత్ తత్రాపి దేవి లభతే సుకృతి కదాచిత్ అన్యస్య దుర్లభం అపాంగమహౌషదంతే కామాక్షి దేశిక కృపాంకురం ఆశ్రయంతః నానా తపో నియమనాశిత పాశబంధాః వాసాలయం తవ కటాక్షం అముం మహాంతః లబ్ధ్వా సుఖం సమాధియః విచరంతి లోకే సాకూత సంలపిత సంభృతముగ్ధహాసం వ్రీడానురాగ సహచారీ విలోకనం తే కామాక్షి కామ పరిపంతిని మారవీర సామ్రాజ్య విభ్రమదశాం సఫలీకరోతి కామాక్షి విభ్రమబలైక నిదిర్విదాయ బ్రూవల్లి చాపకుటిలీకృతి మేవ చిత్రం స్వాధీనతాం తవ నినాయ శశాంకమౌళేహే అంగార్ధరాజ్యసుఖలాభం అపాంగవీరః కామాంకురైక నిలయః తవ దృష్టిపాతః కామాక్షి భక్త
मनसां प्रददाति कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रं तथापि नितराम् अमुमेव दृष्ट्वा सोत्कण्ठयैव रमते किल नीलकण्ठः कामाक्षि मन्मतरिपुं प्रतिमारताप मोहान्धकारजलदा गमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे च करुचिः त्वदपाङ्गकेकी कामाक्षि मन्मतरिपोः अवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं प्रेमागमो दिवसवत् विकचीकरोति लज्जाबरोरजनिवन् मुकुलीकरोति मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदशराजति किं पचानः कामाक्षि केवलमुपक्रम काल एव लीलातरङ्गितकटाक्ष रुचक्षणन्ते नीलालकामधुकरन्ति मनोज्ञनासा मुक्ता रुचः प्रकटकन्द विसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोचनन्ते आकाङ्क्ष्यमाणफलदान विचक्षणायाः कामाक्षि तावककटाक्षक कामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाश बन्धास्फुटं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति गणचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति प्रेमाम्बुराशि सतत स्नापितानि चित्रं कामाक्षि तावक कटाक्ष निरीक्षणानि सन्दुक्षयन्ति मुहुः इन्धनराशिरीत्या मारद्रुहो मनसि मन्मतचित्रबाणुं कालाञ्जनप्रतिभटम् कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावं काञ्चीविहाररसिके कलुषार्तिचोरं कल्लोलयस्वमयिते करुणाकटाक्षं क्रान्तेन मन्मतमदेन विमोह्यमान स्वान्तेन चूततरुमूल गतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रान्तेन मां जननि काञ्चीपुरी विभूषे कामाक्षि केऽपि सुजनाः त्वदपाङ्गसङ्गे कण्ठेन कन्दलित कालिमसम्प्रदायाः उत्तंसकल्पित चकोरकुटुम्बपोषा नक्तन्दिवस प्रसवभू नयना भवन्ति नीलोत्पल
प्रसव कांति निर्दशनेन कारुण्य विभ्रमजुषा तव वीक्षणेन कामाक्षि कर्म जलदेहे कलशी सुतेन पाशत्रयाद्वयममी परिमोचनीयाः अत्यंत चंचलम् अकृत्रिमम् अञ्जनम् किम् जंकारभंगिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु कुताशनसङ्गहीनः कामाक्षिनेत्ररुचि नीलिमकन्दलीते कामाक्षिनित्यमयम् अञ्जलिरस्तु मुक्ति बीजाय विभ्रममदोदय गूर्णिताय कन्दर्पदर्प पुनरुद्भव सिद्धिदाय कल्याणदाय तव देवी दृगञ्चलाय दर्पाङ्कुरो मकरकेतन विभ्रमाणां निन्दाङ्कुरो विदलितोत्पल चातुरीणां दीपाङ्कुरो भवत मिश्र कदम्बकाणां कामाक्षि पालयतु मां त्वदपाङ्गपातः कैवल्यदिव्यमणि रोहणपर्वतेभ्यः कारुण्यनिर्जरपयः कृतमञ्जनेभ्यः कामाक्षि किङ्करित शङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः अल्पीय एव नवम् उत्पलम् अम्बहीना मीनस्य वा सरणिः अम्बुरुहाञ्च किं वा दूरे मृगीदृक् असमञ्च समञ्जनञ्च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभवद्गरळ पङ्किल शङ्करोरसीमाङ्गणे किमपि रिङ्कणमाददानः हेलावधूतललित श्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढिकरोति विदुषां नवसूक्तिदाटी चूताटवीषु बुधकोकिल लाल्यमानां माध्वीरसं परिमलञ्च निरर्गलन्ते कामाक्षि वीक्षणविलास वसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बु तरङ्गभङ्गी कामाक्षि किं तव कटाक्ष महाम्बुवाहः जगर्ति देवि करुणा शुकसुन्दरी ते ताटङ्करत्नरुचि दाडिमकण्डशोणे कामाक्षि निर्भरकटाक्ष मरीचिपुञ्ज माहेन्द्रनीलमणि पञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावा दाक्रामतिश्रुतिमसौ तव दृष्टिपातः किञ्च स्फुटं कुटिलतां प्रकटीकरोति ब्रूवल्लरी परिचितस्य फलं किमेतत् येषा तवाक्षि सुषमा विषमायुधस्य नारा च वर्षलहरी नगराजकन्ये शङ्के करोति शतदा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशु मौळेः बाणेन पुष्पदनुषः परिकल्प्यमान त्राणेन भक्त
மனசாம் கருணா கரேண கோணேன கோமல த்ருஷக ஸ்தவ காம கோட்டி ஷோணேன ஷோஷய சிவே மம சோக சிந்தும் மாரத்ருஹா முகுட சீமணி லால்யமானே மந்தாக்கினி பயசிதே குட்டிலம் சரிஷ்ணுஹு காமாட்சி கோபரபசா ட்வலமானமீன சந்தேகமங்குரயதி க்ஷணமக்ஷிபாதக காமாக்ஷி சம்பலித மௌக்திக குண்டலாம்ஷு சஞ்சத்ஸ்ரித ஸ்ரவண சாமர சாதுரீகஹ ஸ்தம்பே நிரந்தரம் அபாங்கமயே பவத்யா பத்தஷ்சகாஸ்தி மகரத்வஜமத்தஹஸ்தி யாவத் கடாக்ஷரஜனி சமயாகமஸ்தே காமாக்ஷி தாவதசிரான் நமதாம் நராணாம் ஆவிர்பவத்யமிருததீதிதி பிம்பமம்ப சம்வின்மயம் ஹ்ருதய பூர்வ கிரீந்திரஶ்ருங்கே காமாக்ஷி கல்பவிடபீவ பவத்கடாக்ஷஹ தித்சு சமஸ்த விபவம் நமதாம் நராணாம் ப்ருங்கஸ்ய நீலநளினஸ்ய ச காந்தி சம்பத் சர்வஸ்வமேவ ஹரதீதி பரம் விசித்திரம் அத்யந்த சீதலம் அனர்கல கர்ம பாக காகோலஹாரி சுலபம் சுமனோபிரேதத் பீயூஷமேவ தவ வீக்ஷணமம்ப கிந்து காமாக்ஷி நீலமிதம் இத்யயமேவ பேதக அஜ்ஞாத பக்திரசம் அப்ரசரத்விவேகம் அத்யந்த கர்வம் அனதீத சமஸ்த சாஸ்திரம் அப்ராப்த சத்யம் அசமீப கதஞ்ச முக் காமாக்ஷி மாமவது தே கருணா கடாக்ஷஹ பாதேன லோசன ருசேஹே தவ காம கோட்டி போதேன பாதக பயோதி பயாதுராணாம் பூதேன தேன நவ காஞ்சன குண்டலாம்ஷு வீதேன சீதலய பூதர கன்யகே மாம் இதி கடாக்ஷ சதகம் சம்பூர்ணம் ஸ்ரீ குருப்யோ நமஹ.